यह मानसिक प्रणाली के भीतर 5 तत्वों को शुद्ध करने की एक प्रक्रिया है, जिसे योग प्रणाली में भूत शुद्धि के रूप में जाना जाता है। भौतिक शरीर सहित पूरी सृष्टि का आधार है 5 तत्व: पृथ्वी, जल, अग्नि, वायु और आकाश। इन तत्वों की शुद्धि शरीर और मन में स्थिरता लाती है। इस आराधना में हिस्सा लेना उन लोगों के लिए विशेष रूप से लाभदायक है जिन्हें शारीरिक बीमारियां हैं, जो या मानसिक अस्थिरता, अशांत नींद और निरंतर डर की भावना से पीड़ित हैं। पंचभूत आराधना के दौरान कुछ शक्तिशाली प्रक्रियाओं के माध्यम से पंच तत्वों में से प्रत्येक के गुणों तक पहुंच बनाई जाती है। ये प्रक्रियाएं हैं मंत्र यानी ध्वनि, यंत्र यानी आकार, तंत्र यानी मंत्र और यंत्र के उपयोग की तकनीक, और सर्वांग साधना यानी मानव शरीर का आराधना के साधन के रूप में प्रयोग। प्रत्येक तत्व के भौतिक रूप के साथ साथ उससे संबंधित मंत्र और शारीरिक गतिविधि की एक विस्तृत श्रृंखला को एक विशेष प्रकार का स्पंदन उत्पन्न करने के लिए डिजाइन किया गया है, ताकि मानव प्रणाली के भीतर उस तत्व में तालमेल लाया जाए। पंचभूत क्रिया हर महीने होती है और अब हमारे पास मौका है कि इस शक्तिशाली क्रिया में ऑनलाइन भी हिस्सा लिया जा सकता है। गुरुर्देवो महेश्वरः, गुरुः साक्षात् परं ब्रह्म, तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं, तत्पदं दर्शितं येन, तस्मै श्री गुरवे नमः। श्रीब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं, विश्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम्, एकं नित्यं विमलमचलं सर्वधी साक्षिभूतं, भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन, तस्मै श्री गुरवे नमः। अनंत संसार समुद्रधार नौकाहिताभ्यां गुरुभक्तिताभ्यां वैराग्य साम्राज्य पूजनाभ्यां नमो नमः। श्री गुरुपादुकाभ्यां कवित्ववाराश्री विशाखराभ्यां दौर्भाग्यदामालिकाभ्यां दूरीकृतानं रविपतिताभ्यां नमो नमः। श्री गुरुपादुकाभ्यां तथाययो श्रीपतितां समीयु कदाचिदप्याशु दरिद्रवर्या मूकाश्च वाचस्पतितां हिताभ्यां नमो नमः। श्री गुरुपादुकाभ्यां नालीकनिकाशपदाहृदाभ्यां नानाविमोहादिनिवारिकाभ्यां नमज्जनाभीष्टगतिप्रदाभ्यां नमो नमः। श्री गुरुपादुकाभ्यां कृपालिमौली व्रजरत्नकान्ति सरिद्विराज
शिशुकन्यकाभ्याम् प्रपद्वराभ्याम् नतलोकपङ्क्तेः नमो नमः श्रीगुरुपादकाभ्याम् पापान्धकारार्कपरम् वराभ्याम् तापत्रयाहीन्द्रखगेश्वराभ्याम् चाट्याभिशंशोषणवाडवाभ्याम् नमो नमः श्रीगुरुपादकाभ्याम् शमादिषट्टप्रदवैभवाभ्याम् शमादिज्ञानप्रददीक्षिताभ्याम् प्रमादवाङ्ग्रे स्थिरभक्तिताभ्याम् नमो नमः श्रीगुरुपादकाभ्याम् स्वार्चापराणाम् अखिलेष्टताभ्याम् स्वाहा सहायक्षदुरन्दराभ्याम् स्वान्ताच भावव्रतपूजनाभ्याम् नमो नमः श्रीगुरुपादकाभ्याम् कामादिसर्पव्रजगारुडाभ्याम् विवेकवैराग्यनिधिप्रदाभ्याम् बोधप्रदाभ्याम् वृतमोक्षताभ्याम् नमो नमः श्रीगुरुपादकाभ्याम् अनन्तसंसारसमुद्रधार नौकायिताभ्याम् गुरुभक्तिताभ्याम् वैराग्यसाम्राज्यपूजनाभ्याम् नमो नमः श्रीगुरुपादकाभ्याम् कवित्ववाराशीर्षाकराभ्याम् दौर्भाग्यदावाबुधमालिकाभ्याम् धूरीकृतानाम् रविपतिताभ्याम् नमो नमः श्रीगुरुपादकाभ्याम् नन्दाययो श्रीपतितां समीयु कदाचिदभ्याशो दरेन्द्रवर्याम् मूकाशवाच स्मदितां हिताभ्याम् नमो नमः श्रीगुरुपादकाभ्याम् नालीकनिकाशपदाहृदाभ्याम् नानाविमोहादिनिवारिकाभ्याम् प्रवचनाभीष्टगतिप्रदाभ्याम् नमो नमः श्रीगुरुपादकाभ्याम् नमो नमः श्रीगुरुपादकाभ्याम् नमो नमः श्रीगुरुपादकाभ्याम् तदेशप्रसूतस्य सकाशाग्रजन्मनः स्वं स्वं चरित्रं शिक्षणे कृत्यं सर्वमानवाः गृहाचिद्या वनस्पति क्षमया दधर्स्योजसा यद्दे आप्यस्य विद्युतो दिवो वर्षन्ति वर्ष्टयः देशप्रसूतस्य सकाशादागजन्मनः स्वं स्वं चरित्रं शिक्षणे कृत्यं सर्वमानवाः गृहाचिद्या वनस्पति क्षमया दधर्स्योजसा यद्दे आप्यस्य विद्युतो दिवो वर्षन्ति वर्ष्टयः देशप्रसूतस्य सकाशादागजन्मनः स्वं स्वं चरित्रं शिक्षणे कृत्यं सर्वमानवाः गृहाचिद्या वनस्पति क्षमया दधर्स्योजसा यद्दे आप्यस्य विद्युतो दिवो वर्षन्ति वर्ष्टयः देशप्रसूतस्य सकाशादागजन्मनः
स्वं स्वं चरित्रं शिक्षरे पृथ्व्यं सर्वमानवाः चित्या वनस्पति क्षमया दधस्योजसा यत्ते अभ्यस्य विद्युतो दिवो वर्षन्ति वर्षयः देशप्रसूतस्य सकाशादाग्रजन्मनः स्वं स्वं चरित्रं शिक्षरे पृथ्व्यं सर्वमानवाः चित्या वनस्पति क्षमया दधस्योजसा यत्ते अभ्यस्य विद्युतो दिवो वर्षन्ति वर्षयः भवन्ति भूतानि पर्जन्यधन्यसम्भवः यज्ञात् भवति पर्जन्यो यज्ञकर्मसम्भवः आपो अर्ध्यान्वचारिषं रसेना समगस्महि पयस्वानग्नागहि तमांसा सृजसा अन्नात् भवन्ति भूतानि पर्जन्यधन्यसम्भवः यज्ञात् भवति पर्जन्यो यज्ञकर्मसमुद्भवः आपो अर्ध्यान्वचारिषं रसेना समगस्महि पयस्वानग्नागहि तमांसा सृजवर्चसा अन्नात् भवन्ति भूतानि पर्जन्यधन्यसम्भवः यज्ञात् भवति पर्जन्यो यज्ञकर्मसमुद्भवः आपो अर्ध्यान्वचारिषं रसेना समगस्महि पयस्वानग्नागहि तमांसा सृजवर्चसा अन्नात् भवन्ति भूतानि पर्जन्यधन्यसम्भवः यज्ञात् भवति पर्जन्यो यज्ञकर्मसमुद्भवः आपो अर्ध्यान्वचारिषं रसेना समगस्महि पयस्वानग्नागहि तमांसा सृजवर्चसा अन्नात् भवन्ति भूतानि पर्जन्यधन्यसम्भवः यज्ञात् भवति पर्जन्यो यज्ञकर्मसमुद्भवः आपो अर्ध्यान्वचारिषं रसेना समगस्महि पयस्वानग्नागहि तमांसा सृजवर्चसा अग्निदूतं वृणीमहे होतरं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् अग्निमग्निभवीमभिः सदा हवन्त विश्वतिं हव्यवाहं पुरप्रियम् अग्निदूतं वृणीमहे होतरं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् अग्निमग्निभवीमभिः सदा हवन्त विश्वतिं हव्यवाहं पुरप्रियम् अग्निदूतं वृणीमहे होतरं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् अग्निमग्निभवीमभिः सदा हवन्त विश्वतिं हव्यवाहं पुरप्रियम् अग्निदूतं वृणीमहे होतरं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् अग्निमग्निभवीमभिः सदा हवन्त विश्वतिं हव्यवाहं पुरप्रियम् अग्निदूतं वृणीमहे होतरं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् अग्निमग्निभवीमभिः सदा हवन्त विश्वतिं हव्यवाहं पुरप्रियम् अग्निदूतं वृणीमहे
होतरं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् अग्निमग्निभवेमभिः सदा हवन्त विश्वतिम् हव्यवाहं पुरप्रियम् समाश्रित्य वदन्ति सर्वजण्डवः कथागृहसमाश्रित्य वदन्ति सर्व आश्रमः वायो शुक्रुवयामि ते मध्वो अग्रं दिविष्टिषु आयाय सोमवीडये स्वारो देव्योत्पता यथा वायुं समाश्रित्य वर्तन्ते सर्वजण्डवः तथा गृहसमाश्रित्य वर्तन्ते सर्व आश्रमः वायो शुक्रुवयामि ते मध्वो अग्रं दिविष्टिषु आयाय सोमवीडये स्वारो देव्योत्पता यथा वायुं समाश्रित्य वर्तन्ते सर्वजण्डवः तथा गृहसमाश्रित्य वर्तन्ते सर्व आश्रमः वायो शुक्रुवयामि ते मध्वो अग्रं दिविष्टिषु आयाय सोमवीडये स्वारो देव्योत्पता यथा वायुं समाश्रित्य वर्तन्ते सर्वजण्डवः तथा गृहसमाश्रित्य वर्तन्ते सर्व आश्रमः वायो शुक्रुवयामि ते मध्वो अग्रं दिविष्टिषु आयाय सोमवीडये स्वारो देव्योत्पता अमृतं विवृतो ये हविंषि ये चोद्या विवृतो ये मनुष्या हे अमृतं विवृतो ये हविंषि ये चोद्या विवृतो ये मनुष्या पृथिवी भवतं ये श्लोने यावत् पृथिवी भवतं ये श्लोने तेनो मुञ्चतमावसाः नमस्तुत्याद्यावत् पृथिवीव्यामन्तरिक्षं युद्ध्यावे नमस्तुत्याद्यावत् पृथिवीव्यामन्तरिक्षं युद्ध्यावे
हवींषि सूरीश्वरा हवींषि सूरीश्वरा भूमिमङ्गलम् भूमिमङ्गलम् उदकमङ्गलम् उदकमङ्गलम् अग्निमङ्गलम् अग्निमङ्गलम् वायुमङ्गलम् वायुमङ्गलम् गगनमङ्गलम् गगनमङ्गलम् सूर्यमङ्गलम् सूर्यमङ्गलम् चन्द्रमङ्गलम् चन्द्रमङ्गलम् जीवमङ्गलम् जीवमङ्गलम् जगतमङ्गलम् जगतमङ्गलम् देहमङ्गलम् देहमङ्गलम् मनोमङ्गलम् मनोमङ्गलम् आत्ममङ्गलम् आत्ममङ्गलम् भूमिमङ्गलम् उदकमङ्गलम् अग्निमङ्गलम् वायुमङ्गलम् गगनमङ्गलम् सूर्यमङ्गलम् चन्द्रमङ्गलम् जीवमङ्गलम् जगतमङ्गलम् देहमङ्गलम् मनोमङ्गलम् आत्ममङ्गलम् सर्वमङ्गलम् भवतु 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 सर्वमङ्गलम् भवतु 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 सर्वमङ्गलम् भवतु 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 भूमिमङ्गलम् भूमिमङ्गलम् उदकमङ्गलम् उदकमङ्गलम् अग्निमङ्गलम् अग्निमङ्गलम् वायुमङ्गलम् वायुमङ्गलम् गगनमङ्गलम् गगनमङ्गलम् सूर्यमङ्गलम् सूर्यमङ्गलम् चन्द्रमङ्गलम् चन्द्रमङ्गलम् जीवमङ्गलम् जीवमङ्गलम् जगतमङ्गलम् जगतमङ्गलम् देहमङ्गलम् देहमङ्गलम् मनोमङ्गलम् मनोमङ्गलम् आत्ममङ्गलम् आत्ममङ्गलम् भूमिमङ्गलम् उदकमङ्गलम् अग्निमङ्गलम् वायुमङ्गलम् गगनमङ्गलम् सूर्यमङ्गलम् चन्द्रमङ्गलम् जीवमङ्गलम् जगतमङ्गलम् देहमङ्गलम् मनोमङ्गलम् आत्ममङ्गलम् सर्वमङ्गलम् भवतु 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 सर्वमङ्गलम् भवतु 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 सर्वमङ्गलम् भवतु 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 अहङ्कारचित्तानिनाहं न च श्रोत्रजिह्वेन च घ्राणनेत्रे न च व्योमभूमिर्न तेजो न वायु चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं न च प्राणसंज्ञो न वै पञ्चवायु न वास न धातुर्न वा पञ्चकोश न वाक्पाणिपादं न चोपस्थवायु चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं न मे द्वेषरागौ न मे लोभमोहौ न मे वै मदो नैव मात्सर्यभावः न धर्मो न चातो न कामो न मोक्षः चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं न पुण्यं न पापं न सौख्यं न दुःखं न मन्त्रो न तीर्थं न वेदा न यज्ञः